ॐ नमश्चण्डिकायै। तृतीयोऽध्यायः। ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्देरविन्दस्थिताम्। ॐ ऋषिरुवाच। निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकाम्। स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरिशृङ्गन्तोयवर्षेण तोयदः। तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनाम्। चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितम्। विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः। सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः। अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि। आचखानभुजे सव्ये देवीमप्यतिवेगवान्। तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन। ततो जग्राहशूलं सकोपादरुणलोचनः। चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः। जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात्। दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत। तच्छूलं शतधा तेन नीतं स च महासुरः। हते तस्मिन् महावीर्ये महिषस्य च मूपतौ। आजगामगजारूढश्चामरस्त्रिदशार्दनः। सोऽपि शक्तिं मुमोचाथ दिव्यास्तामम्बिकाद्रुतम्। हुङ्काराभिहतां भूमौ पातयामास निष्प्रभाम्। भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः। चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनत्। ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः। बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा। युध्यमानौ ततस्तौ तु तस्मान्नागान्महीङ्गतौ। युयुधातेति संरब्धौ प्रहारैरतिदारुणैः। ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा। करप्रहारेण शिरश्चामरस्य पृथक्कृतम्। उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः। दन्तमुष्टितलैश्चैव करालश्च निपातितः। देवी क्रुद्धा गदापातैश्चूर्णयामास चोत्थतम्। वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम्। उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम्। त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी। बिडालस्यासिना कायात् पातयामास वैशिरः। दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम्। एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान्। कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान्। वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले। निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका। सोऽपि कोपान्महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च। वेगभ्रमणविक्षुण्णा मही तस्य व्यशीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः। धुतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोऽचलाः। इति क्रोधसमात्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत्। साक्षिप्त्वा तस्य वै पाशन्तं बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृते। ततः सिंहो भवत्सद्यो यावत्तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत। तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्थं ततः सोऽभून्महागजः। करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत। ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम्। ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना। ननर्त चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान्। सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः। उवाच तं मदोद्धूतमुखरागाकुलाक्षरम्। देव्युवाच गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यहम्। मया त्वयि हतेऽत्रैव गर्जुष्यन्त्याशु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः। ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत्। प्रहर्षं च परं जग्मुः सकला देवतागणाः। तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः। जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। ॐ श्रीजगदम्बार्पणमस्तु।